शन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। चतुर्दश मंत्रतः उच्चारणं कुर्मः। अन्यत्र धर्मादन्यत्राधर्मात् अन्यत्र अन्यत्रास्मात् कृतात् अन्यत्र भूताच्च भव्याच्च अन्यत्र यत्तत् पश्यसि तद्वद यत्तत् पश्यसि सर्वे वेदा यत्पदमानन्ति तपांसि सर्वाणि च यद्वदन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि तत्ते पदं संग्रहेण ब्रवीमि। ओमित्येतत् ओमित्येतत् सर्वे वेदा यत्पदमामनन्ति इति एतस्मिन् मन्त्रे तं यत्पदम् अर्थात् यत् ब्रह्मात्म तत्वं चैतन्यं सच्चिद्घनात्म स्वरूपं तद विषये एव सर्वेषां वेदानां प्रवृत्तिः इत्यर्थः। यद्यपि वयं पश्यामः वेदेषु अधिकांशभागः तु कर्मकाण्डभागः अस्ति, उपासनाभागः अस्ति,
ब्रह्मनिरूपणभागः वेदान्तभागः तु बहु अल्पः एव। 80% भागः कर्मकाण्डभागः सर्वमन्त्राणाम् आहत्य, 16% भागः उपासनाभागः। अतः उपासनाकाण्डमिति उच्यते। कर्मकाण्डम्, उपासनाकाण्डम्, अनन्तरं ज्ञानकाण्डम्। केवलं 4% एव अस्ति। एवं चेत् सर्वे वेदाः यत् पदमामनन्ति इति कथनस्य तात्पर्यं कथं सिद्धं भवति? परन्तु एवमेव अस्ति। सर्वे वेदाः यत् पदमामनन्ति अर्थात यस्य ब्रह्मणः पदं वदन्ति, मंत्रैः दर्शयन्ति सर्वेपि वेदाः सर्वे मंत्राः, तत्सत्यमेव अस्ति। कथमिति किञ्चित् विचारं कुर्मः। मार्गद्वयमेव अस्ति, प्रवृत्तिमार्गः, निवृत्तिमार्गः इति आरम्भतः वेदान्ते उच्यते। निवृत्तिमार्गः इति श्रेयः, प्रवृत्तिमार्गः इति प्रेयः। अतः श्रेयश्च प्रेयश्च उभे सिनीते। सर्वेपि मनुष्याः श्रेयमार्गम् अथवा प्रेयमार्गम् आश्रयन्ति। एतस्मिन्नेव ग्रन्थे कठोपनिषदि पूर्वम् अस्माभिः पठितम्। एवं मार्गद्वयमेव अस्ति, श्रेयमार्गः प्रेयमार्गः। श्रेयमार्गः इत्युक्ते निवृत्तिमार्गः, प्रेयमार्गः इत्युक्ते प्रवृत्तिमार्गः। प्रवृत्त्या अर्थात कर्मभिः अस्माभिः इच्छानुसृतं प्राप्यते, सः प्रेयमार्गः। प्रेयमार्गः अपि एवमेव अनुसरणीयः नास्ति। नेत्रे निमील्य कर्माणि करणीयानि न भवन्ति। यतः नेत्रे निमील्य कर्माणि कुर्मः चेत् तानि कर्माणि एतस्मिन् जगति सृष्ट्यां भिन्न भिन्न योनीनां प्राप्तये कारणानि भवन्ति। अतः सर्वाः योनयः न योग्याः, दुःखरूपाः सन्ति, कष्टरूपाः सन्ति। तदर्थं तन्निवृत्तये कानिचन कर्माणि तथा सन्ति यानि कर्माणि दुःखतः मोचयन्ति, अर्थात सुखं दापयन्ति। तेषु अपि कर्मसु अर्थात तेषां कर्मणाम् अपि बंधनं तु अस्ति। अर्थात जगति वारं वारं जन्म मरणं तैः कर्मभिः अपि प्राप्यते एव। तानि एव कर्माणि यदि क्रमशः, इत्युक्ते तात्पर्यं किमस्ति? कर्माणि बहूनि सन्ति, सर्वाणि कर्माणि कर्तुं योग्यानि न सन्ति। कर्माणि बहूनि इत्युक्ते अस्माकं मनः बुद्धिः यथा चिन्तयति तथा कर्माणि, तया दृष्ट्या कर्माणि बहूनि सन्ति। परन्तु यदि सर्वाणि कर्माणि कुर्मः चेत् तद् न योग्यं। तदर्थमेव वेदविहितानि कर्माणि इति मार्गे आगच्छन्ति। एते मंत्राः अस्माकं कृते सूचयन्ति यदि निवृत्तिमार्गं प्रति गन्तुं न शक्यते। ईशावास्योपनिषदि आदौ मंत्रद्वयं तदर्थमेव अस्ति। निवृत्तिमार्गनिमित्तम् ईशावास्यमिदगुं सर्वम् इति उक्तं। प्रवृत्तिमार्गनिमित्तं पुनः कर्मविषये उक्तं। कुर्वन्नेवेह कर्माणि जिजीविषेशतं समाह तदुक्तं। तस्य तात्पर्यम् एतदेव अस्ति। यदि एवं न शक्यते तर्हि कर्माणि कुर्वन् शतं समाह जिजीविषेत् इति उक्तम्। एवं ते त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे इति उक्तम्। अर्थात
तैः कर्मभिः बन्धनानि न प्राप्यन्ते इति सूचितम्। एवं विधि निषेध पूर्वकं कर्मणां प्रवर्तनं कर्मणाम् आचरणम् इति सूचितम्। एतत् सर्वं वेदाः एव सूचयन्ति। किमर्थं वेदाः? यतः दीर्घदृष्टि यत्र अस्ति मातुः वेदमातुः मन्त्राणाम् ईश्वरस्य का दृष्टिः? सर्वेपि जीवाः एवं विचिन्त्य यदि कर्माणि न कुर्युः तर्हि वृथा एतस्मिन् जगति नरके एव वासं करिष्यन्ति, अन्यतं वासं करिष्यन्ति। कदा पर्यन्तं वक्तुं न शक्यते। तदपेक्षया एते सर्वेपि जीवाः यदि विहितानि कर्माणि कुर्वन्ति तर्हि अन्यूनं नरके वासः नास्ति। कुत्र भविष्यति? उत्तमानि कर्माणि सन्ति स्वर्गे वासः अस्ति, अथवा मध्यमानि कर्माणि सन्ति चेत् आहत्य नृलोके मनुष्यलोके वा तावद्वा वासः समीचीनः एव। ततोपि अनन्तरं पातालादिलोकानां वासः तु कष्टकरः अस्ति, अर्थात् महादुःखकरमस्ति, महा अज्ञानकरमस्ति। एतदर्थमेव जीवानाम् उपरि कृपया मंत्राः तादृशकर्माणि सूचयन्ति। एवं क्रमं कृत्वा क्रमेण कर्माणि कुर्वन्तः एते जीवाः चिन्तयेयुः, तदा इतोपि कर्मयोग पद्धत्या कर्मयोग बुद्ध्या कार्याणि कुर्युः कर्माणि कुर्युः। कर्मयोग बुद्ध्या कर्माणि कुर्वन्तः शनैः निष्काम कर्म बुद्ध्या कर्माणि कुर्युः पूर्णतः कामनः। एवं कर्मयोग पद्धत्या कर्मयोग शैल्या कर्मयोग बुद्ध्या निष्काम बुद्ध्या यदा कर्माणि कुर्वन्ति तदा अंतः शुद्धये कर्माणि भविष्यन्ति। अंतः शुद्धिः यदा भवति तदा एव स्वविषये विचारः आरभ्यते। स्वविषये विचारः आरभ्यते, प्रश्नाः आरभ्यन्ते चेत् प्रश्नानाम् उत्तराणि लभ्यन्ते। गुरोः शरणं गच्छामः, तत्र गत्वा उपदेशं प्राप्नुमः, उपदेशानां तत्र प्रभावः भवति। यतः अन्तः शुद्धिः अस्ति, साक्षात् उपदेशस्य प्रवृत्ति भविष्यति। तस्मात् कारणात् पुनः निवृत्तिमार्गं प्रति सर्वेपि प्राणिनः जीवाः क्रमेण कृत्वा प्राप्स्यन्ति। एतदेव अस्ति पुरुषार्थचतुष्टयस्य प्राप्तिः, अर्थात् सर्वपुरुषार्थानां प्राप्तिः। तत्र अन्ततो गत्वा सर्वेपि पुरुषार्थाः मोक्षपुरुषार्थं प्रति नयन्ति। एवं क्रमेण कृतं चेत् एतत् सर्वं वेदाः मन्त्राः सूचयन्ति। अन्ततो गत्वा एतत् सर्वं वेदाः यदा सूचयन्ति तर्हि एतत् सर्वं किं तदपि वेदाः सूचयन्ति। जगत् किम् अस्ति, कुतः जायते, कुतः उत्पद्यते, अतः ईश्वरः कः, सः ईश्वरः मायासबलः ईश्वरः। मायासबलः किमर्थम् उच्यते? यतः ईश्वरः मायाशक्तिमाश्रित्य जगत् निर्माति। तर्हि ईश्वरः किं सदा सर्वदा मायाशक्तियुक्तः एव अस्ति? न, ईश्वरस्य स्वरूपं तु इतोपि निर्गुणमेव। एवं एतत् सर्वं एते वेदाः वदन्ति। अतः सर्वमन्त्राणां प्रवृत्तिः आहत्य किं निमित्तमिति? आत्मज्ञानार्थमेव अस्ति, परमात्मज्ञानार्थमेव अस्ति। अतः आत्मज्ञानाय प्रमाणमपि वेदाः एव प्रमाणम्। एतदर्थमत्र उक्तं सर्वे वेदाः यत्पदमामनन्ति इत्यर्थः। पुनः तपांसि सर्वाणि तदपि उक्तं, यद्यपि वयं पठितवन्तः। तपांसि सर्वाणि अर्थात् तपांसि सर्वाणि च यत् वदन्ति। तपः, तप आचरणमस्ति, तपश्चर्या। तपश्चर्या द्वारा यत् प्राप्यते तत् परमात्म प्राप्तिः एव अस्ति।
जगतः भिन्न भिन्न पदार्थानां प्राप्तिश्चेदपि तत्तत् पदार्थ रूपेण परमात्मा एव अस्ति। परमात्मा अस्माभिः अज्ञानेन तत्तत् पदार्थ रूपेण दृश्यते। अज्ञानमिति कारणात् परमात्मा इति बोधः नास्ति। यथा रज्ज्वायाः उपरि सर्पः दृश्यते। सर्पः इत्युक्ते सर्पस्य अस्तित्वं किमपि नास्ति। रज्जुं विहाय सर्पः नास्त्येव, रज्जुरेव अस्ति। तथैव जगत् संपूर्णं परमात्मा एव अस्ति, परन्तु रज्जु सर्पवत् दृश्यते। अर्थात् यद् दृश्यते तत् मिथ्या एव अस्ति, परन्तु मिथ्या एव अस्माकं कृते सत्यम् इति व्यवहारः यदा भवति तस्य कारणं केवलम् अज्ञानम् एव, अन्यथा किमपि नास्ति। एवं चेदपि मंदं शनैः एतेषां द्वारा अनुभवेन आत्मनः ज्ञानाय प्रवृत्तिः जायते एव सर्वेषां। तदर्थं जनाः आचरणम् आचरन्ति, तपः आचरन्ति, ज्ञानमार्गे गच्छन्ति, तपमार्गे गच्छन्ति, भक्तिमार्गं प्रति गच्छन्ति, आश्रयन्ति। एवं एतेषां सर्वेषां द्वारा अपि अन्ततो गत्वा परमात्म प्राप्तिः एव सूच्यते इति तात्पर्यम्। यदिच्छन्तः ब्रह्मचर्यं चरन्ति तदेव प्राप्तुं ब्रह्मचर्यं चरन्ति इति। आहत्य एतत् यत् पदमस्ति तत् पदं किमस्ति? ओम इति उक्तम्। इदानीम् ओम इति एतत् पदं यदा उच्यते तदा ओम इति एकस्य शब्दस्य अर्थः अस्माभिः बोद्धव्यः भवति। एकेन शब्देन उच्यते ओम। ओम इति परमात्मनः नाम अभिधानम्। तदेव पातंजल योग सूत्रे उच्यते तस्य वाचक प्रणवः। प्रणवः एव तस्य परमात्मनः वाचकः। वाचकः इत्युक्ते अभिधानम्। वयं सामान्य भाषायां वदामः नाम नेम, तदेव परमात्मनः इति ओम इति। अर्थात् ओम इति परमात्मनः नाम ओंकारे त्रीणि अक्षराणि सन्ति। तानि त्रीणि अक्षराणि किं सूचयन्ति? किञ्चित् वयं सूक्ष्मतया एकवारम् अवलोकयामः। तत्र अ उ म, अकारः उकारः मकारः, एतानि त्रीणि अक्षराणि सम्मिल्य ओम इति भवन्ति। अकारः इति उच्यते परमात्मनः दृष्ट्या अकार उकार मकाराणां कः अर्थः इति? सृष्टिः अस्ति, सृष्टिकर्ता ब्रह्मा। अकारेण ब्रह्मा इति सूचिता भवति प्रजापतिः। पालनकर्ता विष्णुः, उकारेण विष्णुः इति सूचितः भवति। लयकर्ता शिवः, मकारेण रुद्रः इति सूचितः भवति। एतेषां सर्वेषाम् अर्थात् ब्रह्मा विष्णु शिवः महेशः इति सर्वेषाम् एतद् यत् उत्पन्नं ब्रह्माण्डम् अस्ति, विद्यमानं ब्रह्माण्डम् अस्ति, अथवा प्रलयान्ते लयं प्राप्नोति यत् ब्रह्माण्डम् एतद्, एतेषां ब्रह्माण्डानाम् एतत् सम्पूर्णं वयम् एकां प्रक्रियां पश्यामः। तया दृष्ट्या अस्ति उत्पत्तिः स्थितिः लयः इति। एवं चेत् एतद् यत् सम्पूर्णं ब्रह्माण्डम् अस्ति तत् ब्रह्माण्डं तस्य लोकदृष्ट्या यदि विचारं कुर्मः तर्हि अकारः इति पृथ्वीलोकः, उकारः इति अन्तरिक्षलोकः, मकारः इति स्वर्गलोकः। एतेषामेव
एते ये मंत्राः सन्ति मंत्रदृष्ट्या पश्यामः तर्हि अकारः इति ऋग्वेदः, उकारः इति यजुर्वेदः, मकारः इति सामवेदः। इदानीम् एतत् सम्पूर्णं ब्रह्माण्डं, ब्रह्माण्डम् अधिकृत्य यदा वयं पश्यामः तर्हि एतस्य ब्रह्माण्डस्य अभिमानी परमात्मा एकः एव परमात्मा, तस्य परमात्मनः भिन्नं भिन्नं नाम भवति। कदा इति, यदा एतस्य एव अर्थात ब्रह्मांडे विद्यमानानां सर्वेषाम् अवस्थाः भवन्ति। अवस्थाः इत्युक्ते सूक्ष्मावस्थापि भवति, स्थूलावस्थापि भवति। एवम् अवस्थां पश्यामः तर्हि अवस्थासु अपि अवस्थात्रयम् इति विशिष्यते। का सा अवस्था, काः ताः तिस्रः अवस्थाः, जाग्रत अवस्था, स्वप्नावस्था, सुषुप्त्यवस्था। जाग्रत अवस्था इत्युक्ते यस्मिन् यस्याम् अवस्थायां सर्वे व्यवहाराः भवन्ति। सामान्यतः सूत्ररूपेण वदामः चेत् सूर्योदयादारभ्य सूर्यास्तपर्यन्तं सर्वेषाम् एषा अवस्था जाग्रत अवस्था अंतर्भूता भवति। स्वप्नावस्था सर्वेषां कृते प्रसिद्धमस्ति, सुषुप्त्यवस्था अपि सर्वेषां कृते प्रसिद्धमस्ति, जानीमः। एवम् अवस्थात्रयं भवति। अवस्थत्रिषु अवस्थासु पश्यामः चेत् जाग्रत अवस्थायाम् अहं यत् करोमि, यत् पश्यामि, यत् शृणोमि तस्य अहं साक्षी अस्मि। यथा जाग्रत अवस्थायां कश्चन साक्षी अस्ति तथैव स्वप्नावस्थायामपि कश्चन साक्षी अस्ति। यः स्वप्ने किं किं भवति सर्वं पश्यति, जानाति। जागरणानन्तरं वयं यदि स्वप्नं स्मरामः तर्हि तत्सर्वं स्मरणे आगमिष्यति, स्मृतिपथे भविष्यति। एवम् आहत्य अवस्थाद्वयं, पुनः तृतीय अवस्था अस्ति सुषुप्त्यवस्था। यथा जाग्रत अवस्थायां सर्वं वयं पश्यामः, अस्माकं कृते साक्षात् अनुभवः अस्ति। स्वप्नावस्थायां किम् अस्ति? स्वप्नावस्थायां तस्मिन् समये यद्यपि साक्षात् अनुभूतिः अस्ति परन्तु जागरणानन्तरमेव स्मरणे आगच्छति। तदा प्रश्नः कः भवति, किं जाग्रत अवस्थायां भिन्नः स्वप्नावस्थायां भिन्नः वा इति? तथा नास्ति। तर्कद्वारा विचारेण शास्त्रेण अवगम्यते। जाग्रत अवस्थायाम् अहमेव आसम्, अहमेव अस्मि। स्वप्नावस्थायामपि अहमेव आसम्। तथैव सुषुप्ति अवस्था अस्ति। सुषुप्ति अवस्थायां तु जाग्रत अवस्था इव स्वप्नावस्था इव न किमपि अवबुध्यते। अर्थात स्वप्नावस्थायां यदा अहं व्यवहरामि स्म अथवा जाग्रत अवस्थायां यथा व्यवहरामि तथा सुषुप्त्यवस्थायां तु न ज्ञायते। अर्थात किं तदानीम् आत्मा नास्ति इति। यदि आत्मा नास्ति तर्हि जागरणानन्तरं वाह फर्स्ट क्लास निद्रा आसीत् इति कथं वक्तुं शक्यते? एतस्य अर्थः अस्ति तस्मिन् समये अपि अहम् आसम्, परन्तु यथा जाग्रत अवस्थायां सर्वं दृश्यते इत्युक्ते इन्द्रियाणि, मनः, बुद्धिः सर्वेषां जागृतिः अस्ति, एतेषां व्यवहारः अस्ति, एतेषां व्यवहारम् अहं पश्यामि। स्वप्नावस्थायाम् इन्द्रियाणि लयं प्राप्नुवन्ति, मनः केवलं तिष्ठति, मनः व्यवहारं करोति, अतः तदपि अहं पश्यामि। परं सुषुप्त्यवस्थायां
मनः अपि लयं प्राप्नोति। अतः मम समीपे किमस्ति, यथा स्टेज अस्ति, तत्र लाइट अस्ति, तत् लाइट स्टेज मध्ये कश्चन जनः आगच्छति गच्छति चेत् तद् लाइट तं दर्शयति खलु। स्टेज मध्ये कोऽपि न आगच्छति चेत् तद् लाइट तत् दर्शयति उत न दर्शयति? दर्शयति। कोऽपि न आगच्छति तदपि दर्शयति। तथैव आत्मा एतत् सर्वं तु पश्यन्नस्त्येव, साक्षी तदेव। अहं साक्षी एव। जागृत अवस्थायां सर्वं पश्यामि, स्वप्नावस्थायामपि सर्वं पश्यामि। तथैव सुषुप्ति अवस्थायां किमपि नास्ति तत् पश्यामि। तत्र सर्वत्र किमपि किमपि आसीत् इति दृष्टं, सुषुप्त्यां किमपि नास्ति इति दृष्टम्। अतः नास्ति इति दृष्टं, तस्मात् कारणात् एव जागरणानन्तरम् अहो सुखेन निद्रा आसीत्, सुखेन अस्वाप्सं, न किमपि अपश्यं। किमर्थं? किमपि नासीत्। अर्थात् तस्मिन् समये अपि अहम् अस्मि एव। एतद् यद् जागृत अवस्थायाः बोधः तदुच्यते तस्य यः साक्षी जागृत अवस्थाभिमानी, तस्मिन् समये सः अभिमानं करोति। अतः स्वप्नावस्थायां यः आत्मा सः उच्यते स्वप्नावस्थाभिमानी, सुषुप्त्यवस्थायाम् उच्यते सुषुप्त्यवस्थाभिमानी। अतः जागृत स्वप्न सुषुप्ति तिस्रः अवस्थाः, तिसॄणाम् अवस्थानां यः साक्षी परमात्मा सः अवस्था दृष्ट्या त्रिधा उच्यते। यद्यपि सः एकः एव, परन्तु अवस्था दृष्ट्या यदा उच्यते तदा जागृत अवस्थायाः अभिमानी भवति विश्व, स्वप्नावस्थायाः अभिमानी इति तैजस, सुषुप्त्यवस्थायाः अभिमानी इति प्राज्ञ इति। एवमेव सूक्ष्म इति सूक्ष्म देहस्य इति यथा उच्यते तथा स्थूल देहस्य अपि उच्यते। एवमेव यदा वैयक्तिकम् इति उच्यते तदा समष्टिरपि उच्यते। वैयक्तिकं पश्यामः चेत् विश्वः तैजसः प्राज्ञः इति, परन्तु समष्टिदृष्ट्या यदा पश्यामः तदा जागृत अवस्थायाः अभिमानी समष्ट्यभिमानी इति उच्यते विराट परमात्मा। स्वप्नावस्थायाः अभिमानी हिरण्यगर्भः, सुषुप्त्यवस्थायाः अभिमानी ईश्वरः इति उच्यते। एवं शास्त्रेषु उल्लेखः आहत्य अकारः इति जागृत अवस्था, तस्य अभिमानी विश्वः, विश्वः अपि अकारः। समष्ट्यभिमानी विराट इति अकारः। उकारः वैयक्तिकं तैजसः, समष्टिदृष्ट्या हिरण्यगर्भः विष्णुः। अवस्था स्वप्नावस्था। मकारः प्राज्ञः, समष्टिदृष्ट्या ईश्वरः। अवस्था सुषुप्त्यवस्था। एवम् आहत्य एतत् सम्पूर्णं ब्रह्माण्डं, तस्मिन् ब्रह्माण्डे परमात्मा एव अस्ति। स एव एकः परमात्मा विराट रूपेण, हिरण्यगर्भ रूपेण, ईश्वर रूपेण। कथमिति? यथा अहमेकः एव जागृत अवस्थायां, स्वप्नावस्थायां, सुषुप्त्यवस्थायां, तथैव व्यष्टिदृष्ट्या यथा तथैव समष्टिदृष्ट्या अपि। किम् अहं यदा विश्वः इति उच्यते तदा किम् अहम् अपरः? एकः एव। यदा तैजसः उच्यते तदा किम् अहम् अपरः? सैव। यदा प्राज्ञः इति उच्यते सैव। एवम् एतत् समग्र सृष्टिदृष्ट्या
एतद् यद् उक्तं तदेकमेव परमात्मा क्रोडीकृत्य एकेन पदेन ओम इति पदेन उच्यते। अकार मकार उकाराणाम् एषः अर्थः अस्माभिः दृष्टः। एतत् सम्पूर्णमस्ति परमात्मनः सगुणं स्वरूपम्, सगुण परमात्मा। इदानीं परमात्मा सः एव ओम इति यदुक्तं तद् ओम इति यस्य परमात्मनः नाम विधानमुक्तं सः एव परमात्मा सविशेष निर्विशेष भेदेन उच्यते। सविशेष भेदेन यदा उच्यते तदा सगुण ईश्वरः इति, सगुणं ब्रह्म। निर्विशेष रूपेण यदा उच्यते तदा निर्गुणं ब्रह्म इति। ओम इति सगुण ब्रह्मणः अपि नाम, निर्गुणस्य अपि नाम, सगुणस्य निर्गुणस्य उभयस्य अपि नाम ओम इति अस्ति। अतः ओम इति बहु महत्वपूर्णं पदम्। संक्षेपेण ओम यदुक्तमस्ति तस्य एव विस्तारं भगवान् यमराजः अग्रे करिष्यति। एवं एतदेव अर्थात ओम इति एतत् प्रतीकं स्वीकृत्य उपासना क्रियते। एषा उपासना सविशेष निर्विशेष भेदेन द्विधा भवति। सविशेषेण प्रतीकमाश्रित्य यदा उपासना क्रियते तदा तस्य फलं ब्रह्मलोक प्राप्तिः भवति। निर्विशेषेण प्रतीकमाश्रित्य यदा उपासना क्रियते तदा मूल सत्ता ब्रह्म सत्ता आत्मस्वरूप सत्ता तत्प्राप्यते इति। एवं निरूपयितुम् अग्रिम मंत्रद्वयं प्रारभ्यते। तस्य इदानीं वयम् उच्चारणं कुर्मः। एतद्ध्येवाक्षरं ब्रह्म एतदेवाक्षरं ब्रह्म एतद्ध्येवाक्षरं परम् एतदेवाक्षरं एतद्ध्येवाक्षरं ज्ञात्वा एतदेवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत् यो यदिच्छति तस्य तत् एतदेवाक्षरं ब्रह्म एतदेवाक्षरं परम् एतदेवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत्। अपरं मन्त्रमपि एतदालम्बनं श्रेष्ठम् तदालम्बनं श्रेष्ठम् एतदालम्बनं परम् एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते। ब्रह्मलोके महीयते। एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते। एतत् हि एव अक्षरं ब्रह्म एतत् हि एव अक्षरं परम् एतत् हि एव अक्षरं ज्ञात्वा यः यत् इच्छति तस्य तत् एतत् आलम्बनं श्रेष्ठम् एतत् आलम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते।
एतत् अक्षरम एव हि अथवा एतद् हि एव अक्षरम कथमपि अन्वयं कर्तुं शक्नुमः समानमेव अस्ति एतद् यदक्षरम् ओम इति अस्ति तदेव ब्रह्म एतदेव ब्रह्म ब्रह्म अर्थात एतदेव निर्गुणं सगुणं ब्रह्म इत्यर्थः एतदेव अक्षरम् ओंकारः इति निगुणमपि ब्रह्म निर्गुणमपि ब्रह्म सगुणमपि ब्रह्म एतदेव ब्रह्म एतदेवाक्षरं परम परम च अपरम च एतद् एव हि अक्षरं परम ब्रह्म अपरम ब्रह्म अर्थात सविशेषम निर्विशेषम ब्रह्म परम अपरम इति सविशेषम ब्रह्म एतदेव अक्षरं ज्ञात्वा एतदेव अक्षरम् ओंकारं ब्रह्म यदुच्यते तद् ज्ञात्वा अर्थात सगुण रूपेण ज्ञात्वा निर्गुण रूपेण ज्ञात्वा ज्ञात्वा इत्युक्ते उपास्य उपासनां कृत्वा किं भवति उपासना द्वारा उपासकः उपास्यं प्राप्नोति यदि निर्गुणः निर्गुणं ब्रह्म उपासते तर्हि निर्गुणं ब्रह्म प्राप्नोति यदि सगुणं ब्रह्म उपासते तर्हि सगुणं ब्रह्म प्राप्नोति अतः यस् यद् यद् इच्छति यः यः निर्गुणं ब्रह्म इच्छति सः निर्गुणं ब्रह्म उपासते निर्गुणं ब्रह्म प्राप्यते प्राप्नोति तेन यः सगुणं ब्रह्म इच्छति सः सगुणं ब्रह्म प्राप्नोति सगुण ब्रह्मणः उपासनां करोति अतः यद् इच्छति तस्य तत् एतदालंबनम एतदुक्त्वा अर्थात ओंकार उपासनेन निर्गुणं वा सगुणं वा यदिच्छति तत् ब्रह्म प्राप्तुं शक्नोति एवं उक्तम् अतः एतदेव ओंकारस्य एव आलंबनम उपासना आशयः एतस्य आधारः एतस्य आशयः एतदेव श्रेष्ठम् आलंबनम् अस्ति यतः आलंबनानि बहूनि सन्ति यतः देवाः बहवः सन्ति बहूनां देवानाम् आलंबनेन अपि अन्ततो गत्वा प्राप्तिः तु परमात्मनः विष्णोः एव अस्ति भगवद्गीतायां भगवान् विष्णुः साक्षात् स्वयं स्पष्टतया वदति बहूनां देवानाम् उपासनां सर्वे भिन्न भिन्न रीत्या कुर्वन्ति अन्ततो गत्वा तत्तद् देवद्वारा अर्थात तेन माध्यमेन अहमेव फलं यच्छामि कर्माध्यक्षः तु विष्णुरेव अस्ति भगवान् एव परमात्मा अतः यस्य कस्यापि देवस्य उपासना क्रियते चेत् यत्र कुत्रापि श्रद्धा चेत् फलं तु भगवान् एव यच्छति एवं उदाहरणं यथा यदि कश्चन कस्यचित् उपरि उपकारं करोति चेत् सः यः उपकारकर्ता अस्ति उपकारकः तस्मै धन्यवादं ददाति परन्तु इतोपि धन्यवादं ददाति परमात्मानं प्रति हे भगवन् भवते धन्यवादः अतः वयं वदामः प्रतिदिनं प्रातः उत्थाय ईश्वरस्य कृते धन्यवादार्पणं करणीयम् थैंक्स गॉड अद्य एतद् दिनं प्राप्तम् अन्यथा कः जानाति रात्रौ शयनानन्तरं प्रातः न उत्तिष्ठति समाप्तं भवति ईश्वरः एकं दिनं दत्तवान् अतः कार्यं समाप्तं थैंक्स गॉड धन्यवादः किमपि प्राप्तं यत्किमपि अभवत् निद्रा जागरणं निद्रा प्राप्ता सम्यक् धन्यवादः प्रातः जागरणम् अभवत् धन्यवादः प्रति कार्यनिमित्तं वस्तुतः धन्यवादार्हः तु ईश्वरः एव अस्ति परमात्मा एव अस्ति अतः परमात्मा एव श्रेष्ठम् आलम्बनम् अस्ति परमात्मा एव यस्य कस्यापि देवस्य उपासना कृता चेत् तस्य फलं
परमात्मा द्वारा एव प्राप्यते, माध्यमं सः भवतु तावदेव इति स्पष्टम्। अतः एतदेव आलम्बनं परं, परं च अपरं च, परमालम्बनमपि एतद्, अपरमालम्बनमपि एतदेव। एतदालम्बनं ज्ञात्वा, एतदेव आलम्बनम् अर्थात् ओंकारं ज्ञात्वा, ब्रह्मलोके ज्ञात्वा इत्युक्ते उपास्य प्राप्य, उपासना द्वारा प्राप्य ब्रह्मलोके महीयते। ब्रह्मलोके, ब्रह्मलोके अर्थात यस्य लोकस्य कामना तद्लोकं प्राप्नोति। यदि सः सगुणलोकम् इच्छति तर्हि ब्रह्माजी अस्ति सत्यलोकः, तत्र तद्लोकं प्राप्नोति ब्रह्मलोकमिति। यदि निर्गुणम् उपासते तर्हि आत्मलोकः इत्युक्ते सद्यो मुक्तिः, तत्रैव ब्रह्मलोकं प्राप्य क्रमेण मुक्तिः, आत्मलोकं प्राप्य सद्यो मुक्तिः, तत्रैव ज्ञानं प्राप्तं, ज्ञानादेव मुक्तिः तस्य। एवं तत्र महीयते, महीयते इत्युक्ते तत्र पूजनीयः भवति तल्लोकं प्राप्य इत्यर्थः। एवम् अर्थः अस्ति। इदानीं भाष्यं पश्यामः। बहु सरलमस्ति, विशेषं किमपि नास्ति, व्याख्यायां प्रायः सर्वम् उक्तमेव अस्ति। अतः, अतः इति एकवारं वदामः। अतः तः वाक्षरम् एव अक्षरं ब्रह्म ब्रह्म ब्रह्मा अपरम् अपरम् एतद्धेवाक्षरं परं च एतद्देवाक्षरं परं तयोः हि प्रतीकम् एतदक्षरम् एतदक्षरम् एतद्धेवाक्षरं ज्ञात्वा उपास्य एतद्देवाक्षरं ज्ञात्वा उपास्य ब्रह्म इति ब्रह्म ब्रह्म इति यः यदिच्छति यदिच्छति परमपरं वा परमपरं वा तस्य तद् भवति। तस्य तस्य तद्भवति। परं चेत् ज्ञातव्यम्, परञ्चेत् परं ज्ञातव्यम्, अपरं चेत् प्राप्तव्यम्। अपरं चेत् प्राप्तव्यम्। अतः, अतः इति संगतिः अस्ति, एकेन पदेन संगतिः क्रियते पूर्वमन्त्रात् एतस्य मन्त्रस्य। अतः, अतः अर्थात् ओम इति परमात्मनः नामस्ति। यस्य परमात्मनः विषये अथवा यत् परमात्मानं ओंकारं वेदाः वदन्ति। ब्रह्मचारिणः ब्रह्मचर्यां कुर्वन्ति, तपस्विनः तपस्यां कुर्वन्ति, तपांसि सर्वाणि यद् विषये यत् प्राप्तुमेव मार्गं निर्दिशन्ति। तदेव तद् यत् ब्रह्म अस्ति तद् ओम इति एकेन पदेन उच्यते। तदेव ओम। एतद् यद् ओम अस्ति तद् ओम एवम् अस्ति, अर्थात् तद् ओम वेदाः एवं वदन्ति। अतः, अतः एतद् यद् ओम अस्ति एतदेवाक्षरम्, ततः एतज्जीवाक्षरम् इति मन्त्रस्य शब्दः अस्ति। एतज्जीवाक्षरं ब्रह्म, एतद् हि एव अक्षरं ब्रह्म इत्युक्ते अपरम्। एतद् हि एव अक्षरम् अपरं परं च, अर्थात् अपरं ब्रह्म अपि परं ब्रह्म अपि इत्युक्ते सविशेषं ब्रह्म अपि निर्विशेषं ब्रह्म अपि। परमिति निर्विशेषम्, अपरमिति सविशेषम्। अतः सविशेषं निर्विशेषम् इत्युक्ते सगुणं निर्गुणमिति प्रसिद्धं पदमस्ति। सगुणं ब्रह्म अपि तदेव निर्गुणम्, अर्थात् ओंकारः एव सगुण ब्रह्म निर्गुण ब्रह्म इति
उभयमपि ओंकार इत्यनेन इति नाम्ना सूच्यते इत्यर्थः। यद्यपि सगुणं ब्रह्म, यद्यपि सगुणं ब्रह्म तत्र विष्णुरिति शिव इति ब्रह्मा इति प्रजापतिरिति इत्यादि नाम्ना अपि उच्यते, परन्तु तदपि वक्तव्यं चेत् ओम इति। अतः सर्वेषु मंत्रेषु तेषां मंत्राणाम् उच्चारण समये आदौ ओम इति उच्यते। साक्षात् पूर्णमदः पूर्णमिदम् इति न उच्यते। ओम पूर्णमदः पूर्णमिदम्। साक्षात् सहनाववतु इति न उच्यते। ओम सहना, अर्थात तस्य परमात्मनः स्मरणं नाम प्रथमं क्रियते। तदेव परमात्मा, ओम इत्येव परमात्मा। यथा उक्तं ब्रह्मा विष्णु शिवः अकार उकार मकारः इति। अर्थात तस्मिन् ओंकारे सगुणस्य यावन्तः अपि भेदाः सन्ति ते सर्वेपि भेदाः समाविष्टाः सन्ति। कथमिति, इंद्रः कथं समाविष्टः स्यात् इति प्रश्नः भवितुमर्हति। इंद्रः इति इंद्रदेहः इति कार्यं, तस्य कारणं पिता कः तस्य, सर्वेषां पिता तु अस्माकं पितामहः वा प्रपितामहः वा ब्रह्मा एव। अतः तेषां सर्वेषां देहानां कारणं ब्रह्म प्रजापतिः। प्रजापतिः प्रजापतेः कारणं कुतः उत्पत्तिः, विष्णोः। विष्णुः, विष्णोः उत्पत्तिः अस्ति वा नास्ति। शिवस्य उत्पत्तिः अस्ति वा नास्ति। शिवः विष्णुः एकः एव अस्ति। सः एव परमात्मा शिवरूपेण, सः एव परमात्मा विष्णुरूपेण। यदि एकः एव अस्ति तर्हि विष्णुद्वारा ये अवताराः सन्ति तेपि तदेकमेव सर्वम्। विष्णुद्वारा उत्पन्नः ब्रह्मा, ब्रह्मा जी द्वारा उत्पन्नः सर्वे ते एकमेव। अतः एकम ओंकारं सगुण रूपेण यदा उच्यते तदा सर्वेपि ये भगवान् इति उच्यन्ते, ईश्वरः इति उच्यन्ते, देवः इति उच्यन्ते, तेषां सर्वेषां समावेशः तत्र भवति। अतः तदेव तदेकमेव अक्षरं सगुण रूपेण पश्यामः चेत् सगुण परमात्मा, तस्य परमात्मनः ओम इति नाम तदेव। अतः ओम इति अपरं च परं च इति तयोः हि प्रतीकम् एतदक्षरम्। एतदक्षरं यद् ओम अस्ति इति तयोः, अर्थात सगुण निर्गुणोः सविशेष निर्विशेषयोः तयोः एतत् ओम इति नाम अस्ति। एतदक्षरम्, एतदेव अक्षरं ज्ञात्वा। ज्ञात्वा इत्युक्ते उपास्य, उपास्य ज्ञात्वा, ज्ञा धातुः अस्ति, तस्य अर्थः अत्र ल्यबन्तम् अस्ति सम्बन्धक भूतकृदन्ते। अतः ज्ञात्वा त्वान्तम् अस्ति, अत्र त्वान्तं वा ल्यबन्तं वा यदि वदामः तर्हि अवगत्य अवगम्य इत्यादि रीत्या शब्दः वक्तव्यः भवति। ज्ञात्वा इत्यस्य उपास्य इति किमर्थम् उच्यते? उपास्य एतदर्थम् उच्यते ज्ञानम् उपास्ति, ज्ञानस्य उपासनं करोति, ज्ञानम् उपास्ति इति आशयेन ज्ञात्वा इत्युक्ते उपास्य इति अर्थः भगवता भाष्यकारेण
भाष्ये दत्तः अस्ति उपास्य अर्थात तत्प्राप्य तज्ञात्वा तदुपास्य तत्प्राप्य इत्यर्थः उपास्य ब्रह्म इति अर्थात तद्ब्रह्म तस्य ब्रह्मणः परमात्मनः उपासनां कृत्वा तदुपास्य यः यदिच्छति अर्थात सगुण परमात्मानम् इच्छति चेत सगुण परमात्म प्राप्ति ही शिवो वा विष्णु वा अन्ये देवाः वा अथवा देव्यः देव्यः अपि मूलभूतं तु निर्गुणं ब्रह्म परमात्मा एव एवं यस्य कस्यापि देवस्य इतोपि जगति यत्र यत्र श्रद्धा अस्ति यस्मिनपि देवत्वं दृश्यते तत्र श्रद्धा वर्धते तस्यापि उपासनां करोति चेत् तदपि सिद्ध्यति एव देवाः अपि अतः यदिच्छति परं वा अपरं वा तस्य तद्भवति तद्भवति इत्युक्ते परं चेत् ज्ञातव्यम् अपरं चेत् प्राप्तव्यम् परं चेत् ज्ञातव्यम् निर्गुण परमात्मा निर्गुणं ब्रह्म तस्य प्राप्तिः कथं भवेत् ज्ञानेन यतः प्राप्तस्य प्राप्तिः प्राप्तस्य प्राप्तिः ज्ञानेन अप्राप्तस्य प्राप्तिः कर्मणा यत् अस्माकं समीपे नास्ति तत्प्राप्तव्यं चेत् तदर्थं कर्म अस्ति प्राप्तस्य अहमेव तत्स्वरूपमस्मि अतः अहं तु अप्राप्तः कदापि नास्मि एव अतः प्राप्तस्य प्राप्तिः कथं संभवेत् यथा उपनेत्रस्य वार्ता भवति उपनेत्रं मुखप्रक्षालन समये उपनेत्रम् उपरि स्थापितम् अनन्तरं पठनकार्याय उपनेत्रस्य आवश्यकता आसीत् उपनेत्रं न दृश्यते एव कुत्र गतं सम्पूर्णं गृहं शिरसि स्थापितम् अन्ततो गत्वा एकः बालः वदति किं मातः उपरि पश्यतु तदा तत्र उपनेत्रं प्राप्तं प्राप्तस्य प्राप्तिः आत्मस्वरूपतया एव निर्गुणं ब्रह्म परमात्मा तदेव अस्ति अतः तदेव अहमस्मि परन्तु अहमस्मि इति बोधः नास्ति यतः अहम् अनात्मानं स्वीकृत्य उपविष्टः अस्मि मम बुद्धिं स्वीकृत्य अहं बुद्धिमान् इति वदामि बुद्धिः कार्यं न करोति चेत् बुद्धु इति वदामि बुद्धु इति न संस्कृतपदम् इति उच्यते मूर्खः इति वदामि अथवा अहं मम वैदुष्यं स्वीकृत्य विद्वान् इति वदामि मम इन्द्रियाणि स्वीकृत्य अन्धः बधिरः मूकः वदामि व्यवहारं करोमि देहं स्वीकृत्य व्यवहारं करोमि एवं एतत् सर्वं स्वीकृत्य किं किं स्वीकृतम् अस्ति गणनां कुर्मः चेत् सम्पूर्णमेकं लिस्ट् अस्ति तत् स्वीकृत्य वयं व्यवहरामः अतः अहमिति कुत्र लुप्तः भवति न ज्ञायते एव अज्ञानेन गतः एव एतस्मात् कारणात् तद् अज्ञातम् अप्राप्तः भवति अज्ञानेन अप्राप्तः इव प्राप्तः अप्राप्तः इव भवति अतः तस्य प्राप्तिः तु ज्ञानेन एतदर्थम् उच्यते परं चेत् ज्ञातव्यम् तदहमेव अस्मि इति ज्ञानम् तज्ज्ञानं कथम् उपदेशद्वारा गुरुपदेशद्वारा शास्त्रोपदेशद्वारा उपनिषद्द्वारा तद् ज्ञातव्यं भवति अपरं चेत् प्राप्तव्यम् अपर परमात्मा तदिच्छति परमात्मानम् इच्छति चेत् विष्णुमिच्छति चेत् जपं करोतु एकादशी व्रतं करोतु उपवासं करोतु अनुष्ठानं करोतु द्वादश मंत्राक्षर जपः द्वादश मंत्राक्षर अनुष्ठानं पुरश्चरणं करोतु मंदिरं गन्तव्यं पूजा करणीया तत्कर विष्णु प्राप्तव्या चेत् एवमेव विष्णु हस्तेन आगच्छति
तदर्थम् उपासना करणीया। शिवः प्राप्तव्यः चेदपि एवमेव अस्ति। ब्रह्मा प्राप्तव्यः चेत् रावणं पृच्छतु, कति वर्षाणि तपश्चर्यां कृतवान् तदा ब्रह्माजी प्रसन्नः। कोऽपि प्राप्तव्यः चेत् यः कोऽपि देवः ईश्वरः प्राप्तव्यः चेत् तदर्थं किं करणीयमस्ति? कर्माणि करणीयानि भवन्ति, अतः तत् प्राप्तव्यम् इति। एवं तस्य अर्थः। यतः, यतः अर्थात् यस्मात् एवम् अस्ति अतः इत्युक्ते प्राप्तव्यमस्ति अथवा ज्ञातव्यमस्ति। ज्ञातव्यमस्ति चेदपि ओंकारस्य आलम्बनं स्वीकरोतु, ओंकारद्वारा ज्ञातुं शक्यते। प्राप्तव्यं चेदपि ओंकारस्य आलम्बनं स्वीकरोतु, ओंकारद्वारा प्राप्तुं शक्यते। यतः एवम् अतः यः एवम् अतः आलम्बनम् एतत् ब्रह्म आलम्बनेतद् प्राप्त्यालम्बनानां श्रेष्ठं प्रशस्यतरम् एतदालम्बनम् एतदालम्बनं परमपरं च परापर ब्रह्म विषयत्वात् परब्रह्मविषयत्वात् एतदालम्बनं ज्ञात्वा एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते। परस्मिन् ब्रह्मण्यपरस्मिंश्च ब्रह्मणि अपरस्मिन् च ब्रह्मभूतो ब्रह्मवदुपास्यो भवति इत्यर्थः। ब्रह्मभूतो ब्रह्मवदुपास्यो एवं यतः एवं अर्थात प्राप्तव्यं चेत् तस्मात् अतः एतदालम्बनम्। एतदालम्बनम् इत्युक्ते एतद् ब्रह्म, एतद् यद् ब्रह्म प्राप्ति आलम्बनं, ब्रह्म प्राप्तौ, ब्रह्म प्राप्तुमिच्छति चेत् तदर्थम् आलम्बनम्। आलम्बनम् इत्युक्ते आश्रयः, तस्य आश्रयः स्वीकरणीयः। कः आश्रयः? ओंकारः आश्रयरूपेण स्वीकरणीयः। एतदेव श्रेष्ठम् इत्युक्ते प्रशस्यतरम् अस्ति। लघु लघु देवानाम् अन्येषां देवानां लघु लघु इच्छापूर्त्यर्थं मुख्यः एव, मुख्यं यत् आत्मा परमात्मा अस्ति तदेव उपास्यः इति। एतदालम्बनं परमपरं च, परमर्थात् परापर ब्रह्म विषयत्वात्। परब्रह्म प्राप्तुमिच्छति चेत् एतदालम्बनम्, अपरब्रह्म प्राप्तुमिच्छति चेत् एतदालम्बनम्। तद्विषयत्वात् एतदालम्बनम्। एतदालम्बनं ज्ञात्वा, एतदेव ज्ञात्वा अर्थात् उपास्य, उपासनां कृत्वा ब्रह्मलोके महीयते, ब्रह्मलोकं गत्वा तिष्ठति। कथं प्राप्यते? परस्मिन् ब्रह्मणि अपरस्मिंश्च ब्रह्मणि ब्रह्मभूतः ब्रह्मवदुपास्यः भवति इत्यर्थः। अर्थात उपास्यः, पश्यतु, उपास्यः ब्रह्मवद् ब्रह्मभूतः भवति। यः उपास्यः एषः परमात्मा उपास्यः, उपासकः उपास्य उपास्यं परमात्मानं प्राप्य ब्रह्मवद्, ब्रह्म अर्थात ब्रह्मवद् इत्युक्ते ब्रह्मवद्, ब्रह्म एव, ब्रह्म एव भवति, ब्रह्मवित् ब्रह्म एव भवति, ब्रह्मवद् भवति। ब्रह्मवद् किमर्थम् उक्तं? यतः सगुणलोकं यदा प्राप्नोति, विष्णोः उपासनां करोति, वैकुण्ठलोकं प्राप्नोति। यदा वैकुण्ठलोकं प्राप्नोति, साकेतलोकं वा प्राप्नोति, कैलासं वा प्राप्नोति, एवं तद्वत् तद्लोकं प्राप्नोति चेत् तद्वत् भवति। अर्थात तत्र सारूप्य मुक्तिः, सालोक्य मुक्तिः इत्यादि शास्त्रेषु तत्र तद्लोक प्राप्ति विषये उच्यते। ब्रह्मलोकं प्राप्नोति चेत् ब्रह्म सारूप्यम्, अर्थात यथा ब्रह्मणः रूपमस्ति तथैव रूपं भवति।
सालोक्यम अर्थात तद्लोकम प्राप्नोति, सारूप्यम सालोक्यम इत्यादि प्राप्ति अस्ति। अतः तद्वत् ब्रह्मवत् विष्णुवत् विष्णुलोकं प्राप्य विष्णुवत् तत्र ब्रह्मभूतः भवति, अर्थात तत्स्वरूपं प्राप्नोति। तत्स्वरूपं प्राप्नोति अर्थात यद् यद् लोकं प्राप्नोति तस्मिन् लोके तद्रूपं प्राप्नोति, अथवा तद्लोकं यथा तस्य उपासना तदनुसारं तस्य फलं भवति। एवं निर्गुणम् उपासते चेत् आत्मलोकं ब्रह्मलोकं साक्षात् स्वयं अहं ब्रह्मास्मि इति तस्य बोधः भवति। अतः उपास्य तद्दत् भवति, ब्रह्मभूतो भवति इत्यर्थः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवाद स्वामी जी। धन्यवादः। ओम ओम। धन्यवादः स्वामी। महोदय, अक्षरत्रयस्य लोकः उक्तवान् किल, अकार उकारस्य किम् इति, मकारस्य स्वर्गलोकः, अकारस्य उकारस्य च किमपि उक्तवान् तत्र किम्? आमामां भवता मकारस्य स्वर्गलोकः, अकारस्य अकारस्य पृथ्वीलोकः, पृथ्वीलोकः, उकारस्य अन्तरिक्षलोकः। ओहो, अन्तरिक्षलोकः इत्युक्ते पाताललोकः जानामि, अन्तरिक्षम् ओ। एवं पश्यामः चेत् अन्तरिक्षम् ओ। अन्तरिक्षम् उपरि अधः अपि भवति, पृथिव्याः अधः अपि अन्तरिक्षं, परन्तु अन्तरिक्षमिति उपरि सामान्यतः सूच्यते अन्तरिक्षलोकः। ओ, सप्तलोकाः उपरि भवन्ति, तन्मध्ये यत्किमपि इति अर्थः। हा, तन्मध्ये अन्तरिक्ष अर्थात् पृथिवीति ग्रहः पृथक्, स्वर्गादिग्रहः पृथक्, तन्मध्ये अन्तरमस्ति किल। ओ, आम् आम् आम्। अन्तरं यदस्ति तदेव, तद् गैप् एव सम्पूर्णतया अन्तरिक्षम्। अतः अन्तरिक्षे एव सूर्यः, चन्द्रमाः, तारकाः, तारकाणि, क्षम्यतां, तारकाणि, एते सर्वेपि अन्तरिक्षलोके सन्ति, अन्तरिक्षे इति उच्यन्ते। इतोपि वैदिकदृष्ट्या इतोपि उपरि अन्तरिक्षलोकः इति अस्ति। एतत् आहत्य सम्पूर्णम् अन्तरिक्षं यदा उच्यते आकाशम्, अतः अस्माकं क्षेपणग्रहाः अपि अन्तरिक्षे एव भवन्ति, आहत्य सम्पूर्णम् अन्तरिक्षम् इति उच्यते। परन्तु वैदिकदृष्ट्या अन्तरिक्षलोकः इत्युक्ते इतोपि उपरितनलोकः उच्यते। केवलं शब्दमात्रमेव अस्ति, वाचारम्भणं विकारो नामधेयम्। तर्हि मिलामः।